अथ षट्पञ्चाशत्तमोऽध्यायः। कन्याराशेः चित्रानक्षत्रस्य प्रथमचरणम्। शिव उवाच गया पुर्या महादेवी क्षत्रियो ह्येको वसत्पुरा कुकर्मनिरतो नित्यम् धनाढ्यः कृपणः शठः। स्त्रयभवच्चञ्चला तस्य द्वौ पुत्रौ च वरानने कन्या चैका विशालाक्षी जाता तस्यां वरानने। उद्वाहिता तदा देवी कन्यका व्यभिचारिणी महिषी पुत्रघातं च प्रत्यब्धं चैव कारयेत्। अनेनैव प्रकारेण वयः सर्वं क्षयं गतम्। ततः सर्पेण वै दष्टस्तस्य मृत्युरभूतदा यमदूतैर्महाघोरे निक्षिप्तो नरकार्णवे। 370 वर्षाणि च वरानने भुक्त्वा कष्टं विशालाक्षी गर्भत्वं च ततो गतः। मध्यदेशे विशालाक्षी नरजन्माच्च क्षत्रियः पुत्रो न जायते देवी पूर्वजन्मनि दोषतः। कन्यका रजसा युक्ता विधवा जायते प्रिये महिषी पुत्रघाती च रोगोत्पत्तिश्च जायते। अस्य पापस्य शान्त्यर्थं पुण्यं शृणु वरानने। स्ववित्तस्याष्टमं भागं ब्राह्मणाय ददेततः एकां कृष्णां च गां देवी स्वर्णशृङ्गी सवत्सकां सर्वलक्षणसम्पन्नां वस्त्रमुक्तादिभूषितां। ब्राह्मणाय तदा दद्यात् शय्यादानं विशेषतः गायत्री जातवेदाभ्याम् अयुतं जपमाचरेत्। हवनं तदशांशेन तर्पणं मार्जनं ततः पथि मध्ये वरारोहे पञ्चवृक्षस्य वाटिकां कारयेद्वैभवेनैव विष्णुवृक्षादिभिर्वृतां। भोजये देवी षट्षष्टिं ब्राह्मणान् वेदपारगान् निष्कत्रयसुवर्णस्य प्रतिमां वस्त्रभूषितां ब्राह्मणाय ततो दद्यात् विष्णुपादेन संयुताम्। एवं कृत्वा विशालाक्षी पूर्वजन्म कृतं च यत् पापं प्रणाशये देवी नात्र कार्या विचारणा। काकवन्ध्या च या नारी लभेत पुत्रमुत्तमम्। पुत्रश्च जायते देवी सुरूपेण समन्वितः रोगा सर्वे क्षयं यान्ति नात्र कार्या विचारणा। मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। इति षट्पञ्चाशत्तमोऽध्यायः।